मित्राणि भवतां सर्वेषां हार्दं हार्दं स्वागतम्। अधुना वयं कवीनां विषये पुनः कवीनां याः कृतयः सन्ति तासां विषये पठामः। कस्य रचयिता कः इति प्रश्नः बहुषु परीक्षासु आगच्छति, अतः परीक्षा अग्रे अस्ति, ततः पूर्वम् इमे अंशाः भवद्भिः स्मरणीयाः सन्ति। तर्हि अत्र पश्यतु, प्रथमं रामायणम् अस्ति। तर्हि रामायणस्य रचयिता कः? महर्षिवाल्मीकिः। सप्तकाण्डात्मकम् अस्ति। महाभारतम् 18 पर्वाः सन्ति। तत्र वेदव्यासः, कुमारसम्भवं 17 सर्गाः कालिदासः वर्तते। रघुवंशम् इति अस्ति, 19 सर्गाः सन्ति, तत्र कालिदासः लेखकः वर्तते। बुद्धचरितम् 28 सर्गाः अश्वघोषस्य कृतिः। सौन्दरानन्द 18 सर्गाः अश्वघोषस्य कृतिः। किरातार्जुनीयम् 18 सर्गाः भारवेः कृतिः। शिशुपालवद्धं 20 सर्गाः माघस्य कृतिः। नैषधीयचरितं श्रीहर्षस्य कृतिः, तत्र 22 सर्गाः। तदनन्तरं जानकीहरणम् इति अस्ति। जानकीहरणं कुमारदासस्य वर्तते। तदनु हरविजयम् इति 50 सर्गः। पश्यतु, सर्वबृहत् वर्तते महाकाव्यं यदस्ति। वस्तुतः एतत् सर्गबन्धं महाकाव्यम् इति उच्यते खलु, अतः महाकाव्यम् एतदस्ति। अतः 50 सर्गः यतोहि अधिकाः वर्तन्ते। रत्नाकरस्य वर्तते कृतिः। धर्मशर्माभ्युदयः इति हरिश्चन्द्रस्य। राघवपाण्डवीयम् इति अस्ति। कविराजमाधवभट्टः। तदनु जाम्बवती विजयम् इति अस्ति। पाणिनिः पातालविजयमपि कथ्यते। जाम्बवती विजयं पाणिनिना विरचितं। स्वर्गारोहणं कात्यायनेन। वररुचिः अपि केचन कथयन्ति। कात्यायनस्य नाम वररुचिः अस्ति। महानन्दकाव्यं पतञ्जलिः वर्तते। प्रयागप्रशस्तिः हरिशेणः। प्रयागप्रशस्तिः। तदनु सेतुबन्धः इति अस्ति, प्रवरसेन। हयग्रीववध भर्तृमेण्ठ। तदनन्तरं गौडवहो इति अस्ति, वाक्पति कविः वर्तते। रामचरितम् अभिनन्द। नवसाहसङ्कचरितं पद्मगुप्त। रघुनाथचरितं वामनभट्टवाण। सेतुकाव्यं मातृगुप्तः इति अस्ति। तदनु कादम्बरीसार इति अभिनन्दः वर्तते। रामायणमञ्जरी इति क्षेमेन्द्रः अस्ति। भारतमञ्जरी इति क्षेमेन्द्रः वर्तते। रामायणमञ्जरी पुनः भारतमञ्जरी उभयमपि क्षेमेन्द्रेण रचितं। विक्रमाङ्कदेवचरितं बिल्हण। श्रीकण्ठचरितं मङ्खक। राजतरङ्गिणी, तत्र 8 तरङ्गाः सन्ति, कल्हणेन विरचितं। तदनन्तरं वयं पश्यामः काव्यशास्त्रीयग्रन्थाः के सन्ति। काव्यशास्त्रीयग्रन्थेषु नाट्यशास्त्रं 37 अध्यायाः तत्र सन्ति, आचार्यभरतेन रचितं। काव्यालङ्कारं भामहः। काव्यादर्श परिच्छेदत्रयं वर्तते, दण्डिना विरचितं। ध्वन्यालोकः 4 उद्योताः सन्ति, आनन्दवर्धन। एतदपि प्रश्नः आगच्छति, कः ग्रन्थः केन विभक्तः अथवा केन विभज्यते, कुत्रचित् परिच्छेदेन, कुत्रचित् उद्योतेन, कुत्रचित् प्रकाशेन इति, अतः तत् स्मरणीयं। तदनन्तरं काव्यमीमांसा राजशेखरेण कृतं। दशरूपकम् इति अस्ति। दशरूपकं तत्र 4 प्रकाशाः सन्ति। धनञ्जयेन तत्र दशरूपकं रचितं। तत्र धनिकः अपि आसीत्। केचन वृत्तिकारत्वेन परिगणयन्ति धनिकं। वक्रोक्तिजीवितम् इति अस्ति, कुन्तकेन। तत्र वक्रोक्तिसम्प्रदायस्य प्रवर्तकः अपि कुन्तकः वर्तते। तदनन्तरं व्यक्तिविवेकः इति विमर्शत्रयम् अस्ति, महिमभट्टेन रचितं। व्यक्तिविवेकं। सरस्वतीकण्ठाभरणं भोजराजः वर्तते। शृङ्गारप्रकाशः 37 प्रकाशाः सन्ति भोजराजस्य। औचित्यविचारचर्चा क्षेमेन्द्र। औचित्यसम्प्रदायस्य अपि वर्तते कवि, एषः प्रवर्तकः क्षेमेन्द्रः। औचित्यसम्प्रदायस्य औचित्यविचारचर्चा इति तस्य कृतिः। कविकण्ठाभरणम् इति क्षेमेन्द्रस्य कृतिः वर्तते। तदनु काव्यप्रकाशः दशोल्लासः तत्र वर्तन्ते। मम्मटेन विरचितः ग्रन्थः। तत्र तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि इति तत्र काव्यलक्षणमपि वर्तते। काव्यानुशासनम् इति हेमचन्द्रस्य वर्तते कृतिः।
नाट्यदर्पणः इति रामचन्द्रः पुनः गुणचन्द्रः इति केचन कथयन्ति। भावप्रकाशनं शारदातनयेन विरचितं। चन्द्रालोकः दशमयूखाः सन्ति, जयदेवस्य कृतिः वर्तते। साहित्यदर्पणः दशपरिच्छेदाः तत्र सन्ति, विश्वनाथकविराजमहोदयस्य कृतिः। कुवलयानन्दः अप्ययदीक्षितः, बहुत्र परीक्षासु आगच्छति, कुवलयानन्दस्य लेखकः कः? अप्ययदीक्षितः। पुनः रसगङ्गाधरः, तत्र 4 आननानि सन्ति, आननैः विभक्तः वर्तते रसगङ्गाधरः। पण्डितराजजगन्नाथस्य कृतिः। काव्यशास्त्रीयग्रन्थेषु इमे अंशाः अवश्यं स्मरणीयाः। तदनन्तरं नाट्यग्रन्थाः सन्ति, इमे 10 नाट्यग्रन्थाः। प्रतिज्ञा, यौगन्धरायण इति तत्र 4 अङ्काः सन्ति। भासः वर्तते, पश्यतु, भासस्य 10 कृतयः सन्ति। स्वप्नवासवदत्तं 6 अङ्काः, प्रतिमानाटकं 7 अङ्काः, अभिषेकनाटकं 6 अङ्काः, अभिमारकं 6 अङ्काः, बालचरितं 5 अङ्काः, पुनः चारुदत्तं 4 अङ्काः, पञ्चरात्रं 3 अङ्काः, दूतवाक्यम् 1 एव अङ्कः, एकाङ्की इति कथ्यते। बहुत्र आगच्छति भासस्य विरचितेषु नाटकेषु किम् एकाङ्की वर्तते। दूतवाक्यं पुनः कर्णभारम् उभयमपि एकाङ्की वर्तेते। अतः 1 एव अङ्कः अस्ति, अस्ति इति अङ्की, एकः अङ्कः अस्य अस्ति इति एकाङ्की। पुनः अन्येपि ग्रन्थाः सन्ति, नाट्यग्रन्थाः, यथा उरुभङ्गं भासस्य। वस्तुतः तत्र 13 कृतयः सन्ति भासस्य, न तु 10 इति, 13 कृतयः सन्ति। दूतघटोत्कचम् एकाङ्की वर्तते, उरुभङ्गमपि एकाङ्की वर्तते, मध्यमव्यायोगः अपि एकाङ्की वर्तते। तर्हि इतः पूर्वं मया उक्तं केवलं 2 इति तन्न। अत्र किञ्चित् भवन्तः पश्यन्तु स्पष्टतायै। पश्यतु, दूतवाक्यं, कर्णभारम्, उरुभङ्गं, दूतघटोत्कचं, मध्यमव्यायोगः इति 5 कृतयः एकाङ्किनः वर्तन्ते। तदनन्तरं मृच्छकटिकम् अस्ति, शूद्रकेण विरचितं मृच्छकटिकं, तत्र 10 अङ्काः सन्ति। प्रकरणम् अपि केचन कथयन्ति। मालविकाग्निमित्रं, वस्तुतः मृच्छकटिकं प्रकरणमेव अस्ति, प्रकरणेषु तस्य गणना भवति। नाट्यग्रन्थाः इमे, रूपकग्रन्थाः सन्ति। मालविकाग्निमित्रं 5 अङ्काः वर्तन्ते, कालिदासेन विरचितं। विक्रमोर्वशीयमपि कालिदासेन विरचितं, 5 अङ्काः सन्ति। अभिज्ञानशाकुन्तलं 7 अङ्कात्मकं नाटकं, प्रसिद्धं नाटकं कालिदासेन विरचितं। मुद्राराक्षसं 7 अङ्कात्मकः विशाखदत्तस्य कृतिः। प्रियदर्शिका नाटिका अस्ति, 4 अङ्काः सन्ति, हर्षवर्धनस्य कृतिः। रत्नावली अपि 4 अङ्काः सन्ति, नाटिका वर्तते, हर्षवर्धनस्य कृतिः। नागानन्दः इति, नागानन्दः तत्र 5 अङ्काः सन्ति, हर्षवर्धनस्य कृतिः। वेणीसंहारम् इति भट्टनारायणस्य कृतिः। मालतीमाधवम् इति भवभूतिः विरचितवान्, तत्र मालतीमाधवे 10 अङ्काः वर्तन्ते, वेणीसंहारे 6 अङ्काः सन्ति। अङ्कसङ्ख्या पुनः कवि नाम ज्ञातव्यं। पुनः मालतीमाधवं भवभूतेः कृतिः वर्तते। महावीरचरितमपि भवभूतिना विरचितम्, उत्तररामचरितमपि भवभूतेः कृतिः अस्ति। तर्हि महावीरचरितं पुनः उत्तररामचरितम् उभयोः अङ्कसङ्ख्या 7 वर्तते। सारिपुत्रप्रकरणम् अश्वघोषस्य कृतिः अस्ति, 9 अङ्काः सन्ति तत्र। तदनु कर्पूरमञ्जरी इति षट्टक 4 अङ्काः सन्ति, राजशेखरस्य कृतिः। बालरामायणं 10 अङ्काः वर्तन्ते, राजशेखरस्य कृतिः। कुन्दमाला 6 अङ्कात्मकः, दिङ्नागः इति तस्य कृतिः वर्तते, दिङ्नागस्य। प्रसन्नराघव इति 7 अङ्कात्मकः वर्तते नाट्यग्रन्थः, जयदेवस्य कृतिः। प्रबोधचन्द्रोदयः इति कृष्णमिश्रेण विरचितः आसीत्, 6 अङ्कात्मकः नाट्यग्रन्थः। हनुमन्नाटकमिति अस्ति, हनुमन्नाटकं दामोदरमिश्रस्य कृतिः। सामवतम् अम्बिकादत्तव्यासस्य कृतिः। पार्वतीपरिणयः बाणभट्टस्य कृतिः। मुकुटताडितक इति बाणभट्टस्य कृतिः वर्तते। दशकुमारचरितम् इति दण्डिना विरचितम्। अवन्तिसुन्दरीकथा, इमे एतानि गद्यकाव्यानि सन्ति। तर्हि गद्यकाव्यग्रन्थाः ये सन्ति तेषां कवयः इमे वर्तन्ते। दशकुमारचरितं दण्डिना लिखितं,
अवन्तिसुन्दरी कथा दण्डिना विरचितं, वासवदत्ता कथा वर्तते, सुबन्धुना लिखिता कादम्बरी अपि बाणभट्टस्य कृतिः अस्ति, हर्षचरितमपि बाणभट्टस्य, परन्तु हर्षचरितम् आख्यायिका वर्तते। तदनन्तरं मन्दारमञ्जरी इति विश्वेश्वरपाण्डेयस्य कृतिः वर्तते। तदनु शिवराजविजय इति गद्यकाव्यग्रन्थ वर्तते। शिवराजविजयः इति अम्बिकादत्तव्यासस्य, तत्र TGT संस्कृतमध्ये अस्ति, UP TGT संस्कृतमध्ये अम्बिकादत्तव्यासस्य कृतिः। कथामुक्तावलिः पंडिता क्षमाराव, पुनः ग्रामज्योतिः पंडिता क्षमाराव महोदयस्य अस्ति। तिलकमञ्जरी धनपालस्य, वेमभूपालचरितमिति वामनभट्टबाणस्य कृतिः वर्तते। गीतिकाव्यानि खण्डकाव्यानि अपि इमानि वर्तन्ते, यथा ऋतुसंहारं कालिदासस्य कृतिः, मेघदूतं कालिदासस्य कृतिः, नीतिशतकं भर्तृहरिणा विरचितं, शृङ्गारशतकं, वैराग्यशतकं नाम शतकत्रयं भर्तृहरिणा विरचितम्, अमरुशतकमिति अमरुककविः कृतिः अस्ति। गीतगोविन्दं जयदेवस्य वर्तते। पण्डितराजजगन्नाथस्य गीतगोविन्दं न, गङ्गालहरी, सुधालहरी, आसफविलास, जगदाभरणं, पुनः भामिनीविलास इति पञ्चकृतयः वर्तन्ते खण्डकाव्येषु पण्डितराजजगन्नाथस्य। तदनु गाथा सप्तशती इति हालस्य कृतिः वर्तते। चौरपञ्चाशिका विल्हणस्य, आर्या सप्तशती गोवर्धनाचार्यस्य कृतिः, चण्डीशतकं बाणभट्टस्य, सूर्यशतकं मयूरभट्टस्य, कुटिनीमतम् इति दामोदरगुप्तस्य, पवनदूतम् इति धोयी कवेः वर्तते। धोयी, हंसदूतं तु रूपगोस्वामिनः अस्ति। एतत् SSB संस्कृतपाठ्यक्रमेपि खण्डकाव्यानि वर्तन्ते। तदनन्तरं स्तोत्रकाव्येषु शिवताण्डवस्तोत्रं रावणेन कृतं, सौन्दर्यलहरी शङ्कराचार्यस्य, आनन्दलहरी शङ्कराचार्यस्य वर्तते। शिवमहिम्नस्तोत्रं पुष्पदन्तस्य, गङ्गास्तव इति जयदेवस्य वर्तते। अग्रेपि सुभाषितग्रन्थाः सन्ति, यथा सुदुक्तिकर्णामृतं श्रीधरदासस्य अस्ति, सुक्तिमुक्तावली सिद्धचन्द्रमणिनः, सुक्तिरत्नाकरः इति सिद्धचन्द्रमणिनः कृतिः, सुभाषितसुधानिधिः इति सायणस्य कृतिः, सुभाषितरत्नभण्डागार इति शिवदत्त एवं नारायणरामाचार्यस्य कृतिः वर्तते। कथासाहित्येषु पञ्चतन्त्रं विष्णुशर्मणः, हितोपदेशः नारायणपण्डितस्य, बृहत्कथा गुणाढ्यः, बृहत्कथामञ्जरी क्षेमेन्द्र, कथासरित्सागर सोमदेव, पुरुषपरीक्षा इति विद्यापति, भोजप्रबन्धः इति बल्लाळसेनः, जातकमाला इति आर्यसूरः, उदयसुन्दरी कथा इति सोढ्ढलः वर्तते। तदनन्तरं चम्पूकाव्यानि, चम्पूकाव्येषु दमयन्ती कथा, नलचम्पू वर्तते। नलचम्पू इत्यस्य रचयिता अस्ति त्रिविक्रमभट्टः। तस्य एकापि कृतिः अस्ति मदालसाचम्पू, मदालसाचम्पू पुनः नलचम्पू उभयोः रचयिता त्रिविक्रमभट्टः वर्तते। तदनन्तरं हरिश्चन्द्रस्य जीवन्धरचम्पू इति अस्ति। रामायणचम्पू भोजराजस्य, भारतचम्पू अनन्तभट्टस्य कृतिः। तदनन्तरं दर्शनग्रन्थेषु साङ्ख्यसूत्रम् इति कपिलमुनेः, मीमांसासूत्रं जैमिनेः, वैशेषिकसूत्रस्य रचयिता कणादः अस्ति ऋषिः। ब्रह्मसूत्रमित्यस्य ऋषिः बादरायणः, योगसूत्रस्य पतञ्जलिः, न्यायसूत्रभाष्यस्य वात्स्यायनः वर्तते। साङ्ख्यकारिका इति ईश्वरकृष्णेन विलिखिता तत्र 2 कारिका वर्तन्ते, स्मरन्तु। भामती टीका तत्त्वकौमुदी इत्यस्य वाचस्पतिमिश्रः वर्तते। वेदान्तसारः सदानन्दस्य, तर्कभाषा केशवमिश्रस्य, तत्त्वचिन्तामणिः इति गङ्गेशोपाध्यायस्य कृतिः अस्ति। तदनन्तरं अन्य महत्वपूर्णग्रन्थाः अपि केचन सन्ति, यथा वेदाङ्गज्योतिषस्य आचार्य लगधाचार्यः इति कथ्यते, निरुक्तस्य यास्कः, छन्दसूत्रम् आचार्य पिङ्गलस्य, चरकसंहिता चरकस्य, सुश्रुतसंहिता सुश्रुतस्य, अर्थशास्त्रं कौटिल्येन कृतं, मनुना मनुस्मृतिरचिता, नामलिङ्गानुशासनमिति अमरसिंह अमरकोश इति कथ्यते, अमरसिंहेन विरचितं, कामसूत्रं वात्स्यायनस्य,
रावणबद्ध वा भट्टिकाव्य इति भट्टिकाव्यं कथ्यते। भट्टिना विरचितं। छन्दोमञ्जरी इत्यस्य रचयिता गङ्गादासः, लीलावती बीजगणित इत्यस्य भास्कराचार्यः, अणुभाष्यम् इति वल्लभाचार्यः वर्तते, शङ्कराचार्यः ब्रह्मसूत्रशाङ्करभाष्यस्य रचयिता अस्ति। व्याकरणग्रन्थेषु अष्टाध्यायी पाणिनी, महाभाष्यं पतञ्जलिः, वस्तुतः इमे ग्रन्थाः तु अवश्यं स्मरणीयाः भवन्ति। अष्टाध्यायी इत्यस्य रचयिता अत्र 8 अध्यायाः सन्ति, प्रत्येकम् अध्याये 4 पादाः भवन्ति, अतः आहत्य तत्र 32 पादाः वर्तन्ते। एतत् सर्वम् अस्माभिः ज्ञातव्यं। महाभाष्यं पतञ्जलिना विरचितं, सिद्धान्तकौमुदी भट्टोजिदीक्षितस्य कृतिः, प्रौढमनोरमा भट्टोजिदीक्षितस्य कृतिः, लिङ्गानुशासनं व्याडी इत्यस्य कृतिः वर्तते, भर्तृहरिणा वाक्यप्रदीयं रचितं, मनोरमाकूचमर्दनम् इति पण्डितराजजगन्नाथस्य कृतिः व्याकरणग्रन्थेषु अन्तर्भवति। तदनन्तरं यदि पश्यामः, व्याकरणग्रन्थेषु लघुसिद्धान्तकौमुदी इति वरदराजस्य वर्तते, मध्यसिद्धान्तकौमुदी वरदराजस्य, सारसिद्धान्तकौमुदी वरदराजस्य। तर्हि सिद्धान्तकौमुदी त्रयं वरदराजस्य वर्तते, लघुसिद्धान्त, मध्यसिद्धान्त, सारसिद्धान्तकौमुदी इति। परन्तु वैयाकरणसिद्धान्तकौमुदी इति भट्टोजिदीक्षितस्य कृतिः अस्ति। तदनन्तरं शब्देन्दुशेखरः नागेशभट्टस्य कृतिः, परिभाषेन्दुशेखरः नागेशभट्टस्य कृतिः, काशिकावृत्तिः जयादित्य एवं वामन इत्यस्य, वैयाकरणभूषणसारः कौण्डभट्टस्य, सर्ववर्मा इति विमलसरस्वतीनः। पश्यतु, रूपमाला इत्यस्य रचयिता विमलसरस्वती इति केचन कथयन्ति, वस्तुतः वर्तते। शब्दानुशासनम् इत्यस्य रचयिता हेमचन्द्रः, चान्द्रव्याकरणम् इत्यस्य रचयिता चान्द्रगोमी इति। तर्हि इमे ग्रन्थाः महत्त्वपूर्णाः आसन्। भवतां सर्वेषां कृते धन्यवादाः। वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। यदि भवन्तः चिन्तयन्ति एतत् अन्येषाम् उपयोगी अस्ति तर्हि अन्यत्रापि प्रेषयन्तु, अन्यान् अपि प्रेरयन्तु। परीक्षायाः पूर्वम् एकवारं पश्यन्ति चेत् तर्हि बहवः प्रश्नाः आगमिष्यन्ति, अतः तेषां प्रश्नानां समाधाने ते सफलाः भवेयुः। अस्तु मित्राणि, पुनर्मिलामः। धन्यवादाः, नमस्काराः।